लंकापुरी प्रवेशः। स निर्जित्य पुरीं श्रेष्ठां लंकां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः। आद्वारेण महाबाहुः प्राकारमविपुप्लुवे निशिलंकां महासत्त्वो विवेश कपिकुञ्जरः। प्रविश्य नगरीं लंकां कपिराजहितं करः चक्रे अथ पादं सव्यं च शत्रूणां स तु मूर्धनि। प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः सा महापदमास्ताय मुक्ता पुष्पविराजितम्। ततस्तु तां पुरीं लंकां रम्यामभिययौ कपिः हसितोत्कृष्टनिनदैस्तूर्य घोषपुरःसरैः। वज्राङ्कुशनिकासैश्च वज्रजालविभूषितैः गृहमुख्यैः पुरी रम्या बभासेद्यौरिवाम्बुदैः। प्रज्ज्वाल तदालंका रक्षो गणगृहैः शुभैः सीताभ्रसदृशैः चित्रैः पद्मस्वस्तिकसंस्थितैः। वर्धमानगृहैश्चापि सर्वतः सुविभूषिता तां चित्रमाल्याभरणां कपिराजहितं करः। राघवार्धं चरन् श्रीमान् ददर्श च ननन्द च भवानात् भवनं गच्छन् ददर्श पवनात्मजः। विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्राव मधुरं गीतं त्रिस्थानस्वरभूषितम्। स्त्रीणां समृद्धानां दिवि चाप्सरसामिव शुश्राव काञ्चीनिनदं नूपुराणां च निःस्वनम्। सोपाननिनदां चैव भवनेषु महात्मनाम् आस्फोटितनिनादांश क्ष्वेलितांश ततस्ततः। शुश्राव जपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतां चैव यातु दानान् दर्शसः। रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षोबलं महात्। ददर्श मध्यमे गुल्मे रावणस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गो अजिनाम्बरवाससः। दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तदा कूटमुद्गरपाणिंश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तदा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिगौतमहस्तांश्च विचित्रकवचोज्ज्वलान्
नाति स्थूलान् नाति कृशान् नाति दीर्घाति ह्रस्वकान् नाति गौरान् नाति कृष्णान् नाति कुब्जान् न वामनान् विरूपान् बहुरूपांश सुरूपांश सुवर्चसः ध्वजीन् पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रणस्य महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यात मद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिकाभिः समावृतम् प्राकारावृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपानिभं दिव्यं दिव्यनादविनादितम् वाजिहेषितसङ्गुष्टं नादितं भूषणैस्तदा रथैर्यानैर्विमानैश्च तदा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीरैर्यातुदानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश महाकपिः स हेमाजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितां तम् परार्ध्यकालागरुचन्दनाक्तं स रावणान्तः पुरमाविवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे 4th सर्गः।